प्रधानमंत्री नरेंद्र मोदी अद्य गांधीनगरे भाजपादलस्य महापौरसम्मेलनं सम्बोधयिष्यति। द्विदिवसीयास्मिन् सम्मेलने नगरीकरणे, नगरविकासप्रकरणे च भविष्यति चर्चा। भाजपाध्यक्षः जेपी नड्डा इत्यस्य द्विदिवसीय गुजरात यात्रा अद्यारभ्य। यात्रावधौ नड्डा नैकेषु कार्यक्रमेषु भविष्यति सम्मिलितः, अपि च स्थानीयनेतृभिः साकं करिष्यति उपवेशनम्। विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण अमेरिकादेशस्य यात्रायां लैटिन अमेरिका कैरिबियन समूहैः साकम् उपवेशने आर्थिकपरिष्कारेषु सहमतिः कृताः। भारत फ्रांस संयुक्तारबामीरातस्य त्रिपक्षीयोपवेशनेन सहैव 8 देशानां विदेशमन्त्रिभिः सह अपि द्विपक्षीयोपवेशनं कृतम्। मेक्सिको देशस्य मध्यप्रशान्ततटे सोमवासरे 6.7 इति तीव्रतया भूकम्पः आगतः। तीव्रक्षोभैः भूमिः कम्पन्ना। भूकम्पकारणेन एकः जनः मृत्युमुपगतः, सहैव अनेकानि भवनानि क्षतिग्रस्तानि। मेक्सिको नगरे विद्युदापूर्तिः प्रभाविता। अनेन नैकेषु क्षेत्रेषु यातायातं प्रभावितम् अभवत्। 20 विश्वचषकस्पर्धा मालिकातः पूर्वं विश्वविजेतृम् ऑस्ट्रेलियादेशं सम्मुखीकर्तुं भारतमस्ति उद्यतम्। तिसृणां 20 क्रीडानां स्पर्धा मालिकायाः प्रथमं द्वन्द्वम् अद्य मोहाली नगरे क्रीडिष्यते। अभिवादये, अहमस्मि रचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेंद्र मोदी गुजरातस्य राजधान्यां गांधीनगरे भाजपा इति दलस्य आयोज्यमानं राष्ट्रिय महापौरसम्मेलनं दृश्यश्रव्य अन्तर्जालीय माध्यमेन उद्घाटयिष्यति। प्रधानमन्त्री मोदी एतस्मिन् द्विदिवसीये सम्मेलने भाजपादलस्य सर्वेषां महापौराणाम् उपवेशनं सम्बोधयिष्यति। देशस्य भाजपाशासितनगरीय स्थानीयनिकायानाम् 21 संख्याकाः महापौराः उपमहापौराः द्विदिवसीये कार्यक्रमे सहभागं करिष्यन्ति। ध्येयमिदं यत् भाजपादलस्य सुशासनप्रकोष्ठेन अस्य सम्मेलनस्य आयोजनं क्रियते। अत्रावसरे प्रधानमन्त्री मोदी नगरीय विकासस्य विषये आमन्त्रित अतिथिजनानां मार्गदर्शनं करिष्यति। एतस्मिन् एव सन्दर्भे प्रधानमन्त्रिणा ट्वीट माध्यमेन उक्तं यत् एषः एकः अवसरः अस्ति यत्र सर्वैः मिलित्वा अत्याधुनिकनगराणां निर्माणार्थं प्रयासाः करणीयाः। भाजपादलस्य राष्ट्रियाध्यक्षः जेपी नड्डा अपि उद्घाटनसमारोहे भागं भजिष्यति। द्विदिवसीये कार्यक्रमे महाराष्ट्रस्य उपमुख्यमन्त्री देवेन्द्र फडणवीसः, केन्द्रीयावास नगरीय कार्यमन्त्री हरदीप सिंह पुरी चापि सहभागं करिष्यतः। भाजपाध्यक्षः जेपी नड्डा गुजरातस्य द्विदिवसीय यात्रार्थं ह्यः रात्रौ अहमदाबादं सम्प्राप्तवान्। भाजपाध्यक्षः स्वद्विदिवसीय यात्रावधौ नैकेषु कार्यक्रमेषु भागं ग्रहीष्यति। जेपी नड्डा अद्य प्रातः 9 वादने गांधीनगरस्थ नभोई इत्येतस्मिन् क्षेत्रे पटेल फार्म इत्यत्र भाजपा कृषकसमूहस्य तत्त्वावधाने आयोजितस्य नमो कृषक पंचायत ई-बाइक इत्यस्य कार्यक्रमस्य आरम्भं करिष्यति। अनन्तरम् असौ गांधीनगरस्थ भाजपादलस्य महापौरसम्मेलने भागं ग्रहीष्यति। अद्य सायंकाले असौ मोरबी इत्यत्र एकं भव्यं मार्गीय कार्यक्रममपि करिष्यति। अनन्तरं वीराञ्जलि कार्यक्रमे अपि भागं ग्रहीष्यति। भाजपाध्यक्षः श्वः प्रातः गांधीनगरस्थ प्रदेश भाजपा कार्यालये श्रीकमलम् इत्यत्र प्रदेश भाजपा पदाधिकारिभिः समम् उपवेशनं करिष्यति। अनन्तरं प्रदेश भाजपा कार्यालये एव असौ गुजरातनगरतः भाजपादलस्य लोकसभायाः राज्यसभायाः च सांसदैः साकम् उपवेशनं करिष्यति। मध्याह्ने जेपी नड्डा अहमदाबादस्थ टैगोर सभागृहे प्रोफेसर्स समिट इति आचार्यसभां सम्बोधयिष्यति। विदेशमन्त्री एस जयशंकरः ह्यः संयुक्तराष्ट्रमहासभायाः उच्चस्तरीयसत्रात् पूर्वम् अनेकानि द्विपक्षीयानि बहुपक्षीयानि च उपवेशनानि अकरोत्। जयशंकरः भारत लैटिन अमेरिका कैरिबियन समूहोपवेशनेन सह एतस्य आरम्भं कृतवान्। तेन लैटिन अमेरिका कैरिबियन समूहानां प्रमुखैः सह
उपवेशनं कृतं। भारत लैटिन अमेरिका कैरिबियन समूहोपवेशनस्य अनन्तरम् एकस्मिन् वक्तव्ये उक्तं यत् अर्जेन्टीना देशस्य अस्थायी अध्यक्षतायाम् आयोजितायां भारत लैटिन अमेरिका कैरिबियन समूहोपवेशने कोविड महामार्याः अनन्तरम् आर्थिकपरिष्कारस्य दिशि विकासानां समीक्षा कृता, अपि च व्यापार वाणिज्य कृषि खाद्य ऊर्जा सुरक्षा स्वास्थ्य सूच्यौषधोत्पादनसदृशेषु क्षेत्रेषु च मिलित्वा कार्यकरणार्थं सहमतिः कृता। पक्षद्वयेन परस्परहितानां क्षेत्रीय बहुपक्षीय विषयेषु अपि चर्चा कृता। सममेव विदेशमन्त्री डॉक्टर जयशंकरः प्रथमस्य भारत संयुक्तारबामीरात फ्रांस इत्यस्य त्रिपक्षीय मन्त्रिस्तरीयोपवेशने भागं गृहीतवान्। विदेशमन्त्री डॉक्टर जयशंकरः अमेरिकादेशस्य यात्रावधौ 50 द्विपक्षीय बहुपक्षीय उपवेशनेषु भागं ग्रहीष्यति। अस्मिन् क्रमे असौ 8 देशानां विदेशमन्त्रिभिः सह मिलितवान्। सर्वप्रथमं विदेशमन्त्री डॉक्टर जयशंकरः त्रिनिदाद टोबैगो देशस्य अमेरी ब्राउन इत्यनेन सह द्विपक्षीयोपवेशनम् अकरोत्। तदनन्तरं सः अल्बानिया देशस्य विदेशमन्त्रिणा ओल्टा जहाका इत्यनया सह मिलितवान्। द्वौ नेतारौ द्विपक्षीय सम्बन्ध सुदृढीकरण दिशि चर्चां कृतवन्तौ। विदेशमन्त्री डॉक्टर जयशंकरः माल्टा देशस्य विदेशमन्त्रिणा इयान बोर्ग इत्यनेन सह अपि मिलितवान्। विदेशमन्त्री डॉक्टर जयशंकरः मिस्रदेशस्य विदेशमन्त्रिणा समेह शौरी इत्यनेन सह अपि मेलनं कृतवान्। उपवेशनानन्तरं डॉक्टर जयशंकरः उक्तवान् यत् रक्षा व्यापार निवेश क्षेत्रेषु अस्माकं द्विपक्षीय सम्बन्धाः दृढतया वर्धन्ते। नवम्बर मासे इंडोनेशिया देशस्य बाली नगरे G20 शिखर सम्मेलनात् प्राक् विदेशमन्त्री डॉक्टर जयशंकरः अमेरिका देशस्य यात्रावधौ इंडोनेशिया देशस्य विदेशमन्त्रिणा रेटनो मार्सुडी इत्यनया सह मिलितवान्। भारत सिंगापुर संयुक्त मन्त्रिस्तरीय प्रतिनिधिमण्डलेन ह्यः प्रधानमन्त्रिणा नरेन्द्र मोदिना सह मिलित्वा ISMR इति भारत सिंगापुर मन्त्रिस्तरीय वार्ता सम्मेलनस्य परिणामानां सूचना प्रदत्ता। प्रतिनिधिमण्डले सिंगापुर देशस्य उपप्रधानमन्त्री वित्तमन्त्री च लॉरेंस वोंग, सिंगापुरस्य व्यापारोद्योगमन्त्री गान किम योंग, भारतस्य वित्तमन्त्री निर्मला सीतारमण च सम्मिलिताः आसन्। प्रतिनिधिमण्डलेन विशेषतया अन्तर्जालीय सम्पर्क, वित्तीय प्रौद्योगिकी, हरित अर्थव्यवस्था, कौशल विकास, खाद्य सुरक्षा सदृशानि क्षेत्राणि समेत्य विस्तृत प्रकरणेषु प्रधानमन्त्रिणे सूचना प्रदत्ता। नवदिल्ल्यां एशिया पैसिफिक इंस्टीट्यूट फॉर ब्रॉडकास्टिंग डेवलपमेंट इत्येतस्य संस्थानस्य 47तमवार्षिक सभायाः आयोजनम् अभवत्। सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः कार्यक्रमस्य उद्घाटनं कृतवान्। कार्यक्रमं सम्बोधयता सूचना प्रसारण मन्त्रिणा अनुराग सिंह ठाकुरेण कोरोना महामारी काले दूरदर्शन आकाशवाणीं समेत्य अन्य वाहिनीभिः यत् उत्कृष्टं कार्यं समाचारितं तस्य प्रशंसा कृता। I would specially appreciate Indian Public Service broadcaster, which is Doordarshan and All India Radio, as they very satisfactorily delivered on their mandate of public service and stood strong with the people during the testing times of the pandemic. Thank you for being there. Even the other Indian broadcasters and Indian media in general ensure that COVID-19 awareness messages, important government guidelines, and free online consultations with doctors reached everyone in nook and corner of the country. Expert opinions through programs like Doctor Speak and campaigns such as Mask Up India by the public broadcaster Doordarshan played a very significant role at the time when fake news on the pandemic became a menace. तेन इदमपि उक्तं यत् पत्रकारैः पक्षपातं विना सम्यक् रूपेण वार्ताः जनेभ्यः प्रदातव्याः। Our mainstream media organizations have a great challenge to provide truthful, accurate, reliable news faster while preserving media ethics and values. Real journalism
is about facing the facts, presenting the truth, letting all sides the platform to present their views. I strongly believe that journalists are duty bound to report news without fabrication, despite temptations to compete with those who propagate false news. कार्यक्रमे प्रसारभारत्याः कार्यकारी अधिकारी मयङ्काग्रवालः लाइफ टाइम अचीवमेंट अवार्ड 2022 इत्येतेन पुरस्कारेण सम्मानितः। Doordarshan and All India Radio lived up to their highest standards of public broadcaster during the COVID period. DD and AIR channels across the country and even all the relay transmitters, they functioned 24/7 without a break, disseminating information on COVID to the people. Stories of COVID warriors from nook and corner of the country, ground reports, beneficiary bites, Mask Up India campaign, doctors speak, taking live question and answers from the people in regional and local languages throughout the country. केन्द्रीयावासनगरीय कार्यमन्त्रालयेन स्वच्छतायाः अपशिष्ट प्रबन्धनस्य च क्षेत्रे सकारात्मक परिवर्तनम् आनेतुं स्वच्छता नवाचार चैलेंज इत्येषः प्रत्याह्वानः आरब्धः। प्रधानमन्त्रिणः आत्मनिर्भर भारत मेक इन इंडिया इत्येतयोः अभियानयोः अनुरूपं स्वच्छ भारत मिशन शहरी 2.0 इत्येषः प्रत्याह्वानः उद्यम विकासार्थं सक्षम वातावरणं वर्धिष्यते। ह्यः दिल्ल्याः अम्बेडकर इंटरनेशनल सेंटर इत्येतस्मिन् केन्द्रे केन्द्रीयावासनगरीय कार्यमन्त्री हरदीप सिंह पुरी 30 स्टार्टअप विजेतृभिः सह मेलनं कृतवान्, ये देशस्य नैकेषु क्षेत्रेषु स्टार्टअप इति नवाचार माध्यमेन स्वव्यवसायेषु वृद्धिं कृतवन्तः। अत्रावसरे केन्द्रीयमन्त्रिणा उक्तं यत् नवाचारस्य अनेकाः सम्भावनाः सन्ति। सप्ततितः अपि अधिकानि यूनिकॉर्न इत्येतानि प्राप्य भारतं नवाचारस्य दिशि उद्यमितायाः वर्धनं कृतवान्। All 30 that I saw, they broadly converge into 2 or 3 main areas. They conform to themes which have been set up. And I think for me, this is the most important part of our Swachhta campaign, which started out as a project of the government and then became a Jan Andolan, which is a project of the people. And when you have these youngsters participating through their startups in such a project, I think you can say with a degree of satisfaction, I never say we have arrived, because that means you've already done what you had to. But we are well on the way towards achieving the goals that we had set out. मेक्सिको देशस्य मध्य प्रशांत तटे सोमवासरे 6.7 इति तीव्रतया भूकम्पः आगतः। यद्यपि साम्प्रतं यावत् अनेन कस्याः अपि महत्क्षतेः सूचनाः न प्राप्ताः। अमेरिकायाः भूगर्भिक सर्वेक्षणस्य अनुसारं भूकम्पस्य केन्द्रम् अक्विला इत्येतस्मात् क्षेत्रात् 37 किलोमीटर मिते दूरे स्थिते कोलिमा मिचोआकन राज्ययोः सीमे समया 1.15 किलोमीटर मितायां गंभीरतायाम् आसीत्। आरम्भे भूकम्पस्य तीव्रता 5.7 इति प्रतिपादिता। कोलकोमननगरे भवनेषु आंशिक क्षतिः अभवत्, परं कस्याः अपि महत् क्षतेः सूचनाः न प्राप्ताः। ध्येयमिदं यत् मेक्सिको देशे गतशताब्दस्य 85तमवर्षस्य 17-2000तमवर्षस्य च सेप्टेम्बर् मासस्य 19 दिनाङ्के तीव्र भूकम्पः आगतः। ब्रिटेनस्य महाराज्ञ्याः एलिजाबेथ द्वितीया इत्येतस्याः ह्यः सायङ्काले अन्तिम संस्कारस्य अनन्तरं विंडसर कैसल इत्यत्र भूसमाधिः अभवत्। राजपरिवारः सहस्रसङ्ख्याकाः जनाः च दिवङ्गतायै महाराज्ञै श्रद्धाञ्जलिं दत्तवन्तः। 20-20 विश्व क्रिकेट चषक स्पर्धा मालिकातः प्राक् विश्व विजेतृम् ऑस्ट्रेलिया देशं सम्मुखीकर्तुं भारतम् उद्यतमस्ति। तिसृणां 20-20 क्रीडानां क्रिकेट स्पर्धा मालिकायाः प्रथमं द्वन्द्वम् अद्य मोहाली नगरे क्रीडिष्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।